हत्वा यतुमतुलबलं वालिनं या च वृत्त्या वर्षावेलामनैषीर्विरहतरलितस्त्वं मतङ्गाश्रमान्ते कृष्णा सुग्रीवेणानुजोक्त्या सभयमभियता व्यूहितां वाहिनीं ताम् वृक्षाणां वीक्ष्य दीक्षु द्रुतमथ दयिता मार्गणायवनम्रां सन्देशं चाङ्गुलीयं पवनसुतकरे प्रादिशो मोदशाली मार्गे मार्गे मम मार्गे, मार्गे। कपिभिरपि तथा त्वत्प्रियासप्रयासैः कृष्णा त्वद्वार्ता कर्णनोद्यद् गरुदुरुजव सम्पाति सम्पाति वाक्या प्रोत्थिर्ना नो दीरन्तर्नगरि जनकजां वीक्ष्य दत्वाङ्गुलीयं प्रक्षुद्योद्यानमक्षपणचणरणः सोढबन्धो दशास्यम् ृष्वा प्लुष्ट्वा चलङ्कां झटिति स हनुमान् मौलिरत्नं ददौ ते कृष्णा त्वं सुग्रीवां ददादिप्रबलकपिचमुक्रविक्रान्तभूमि चक्रोऽक्रम्यपारे पारे। चरेन्द्रानुजा श्रीयमाणा प्रोक्तां शत्रुवार्तां रहसि समयन् प्रार्थना प्रार्थरोष प्रास्ताग्नेयास्रतेजः त्रसदुदधिगिर लब्धवान् मध्यमार्गम् कृष्णा किशैराशान्तरोपाहृतगिरिनिकरैः सेतुमाधाप्ययातो या तून्यामध्यदंष्ट्र नखसिखसि नखसिखरिशिलाशालस्रैस्वसंज्ञैः व्याकुर्वन् सानुजस्त्वं समरभुवि परं विक्रमं शक्रजेत्रा वेगा पथगपति गर् मारुतैर्मोचितो भूः कृष्णा सौमित्रीस्त्वत्र शक्तिप्रहृति गलदसूर् वात जानीतशैला घृणात्राणानुपेतो यकृनुत कृसुकुसृति श्लाघिनं मेघनादं मायाक्षोभेषु वैभीषण वचन हृतस्तम्भनः कुम्भकर्णम् सम्प्राप्तं कम्पितोलमखिलछमो दक्षिणं व्यक्षिणोस्त्वम् कृष्णा गृह्णम्बारि सम्प्रेषित रथकवचौ रावणेनाभियुध्यन् ब्रह्माश्रेणास्य बिन्दन् गलततिमबलाम् अग्निशुद्धां प्रगृह्णन् देवश्रोणीवरो जीविता समरमृतैरक्षतैरुक्षसङ्गैः लङ्का भर्त्रा च निजनगरमगाः स्वप्रियः पुष्पकेण कृष्ण प्रीतो दिव्याभिषेकैरयुत समधिकान् वत्सरान् पर्यरं सिः मैथिल्यां पापवाच शिव शिव किल तां गर्भिणीमभ्यहासिहि शत्रुघ्नेनार्दयित्वा लवणनिचिचरं प्रार्दय शूद्रपासं కృతవసతి రూపా సూతీతృష్ణ वाल्मीकि स्वत्सुतोद्घापिता मधुरकृतेर् आज्ञया यज्ञवाटे सीतां त्वय्याप्तु कामे क्षितिमविसदसौ त्वं च कालार्तितो भूः स्वयमथ सरयु मग्ननिःशेषभृत्यैः सकं नाकं प्रयातो निजपदमगमो देववैकुण्ठमाद्यं कृष्णा सोयम् मत्यावतारास्तव खलु नियतं मत्या स्वजनमपि, भवेत् भवेत्कामधर्मातिसत्या नो चेत् स्वात्मानुभूतेः क्वनु तव मनसो विक्रियाचक्रपाणे सत्त्वं सत्वैकमूर्ते पवनपुरपते व्याधुनो व्याधितापान् नो चेत् स्वत्सानुभूते क्वनु तव मनसो विक्रियाचक्रपाणे सत्त्वं सत्वैकमूर्ते पवनपुरपते व्याधुनो व्याधिपतापान् नो चेत् स्वात्मानुभूते व मनसो विक्रियाचक्रपाणे सत्वं सत्त्वैकमूर्ते पवनपुरपते व्यादुनो व्यादितापान् कृष्णा श्रीरामचरितमानम्पदि ऐदव दशकं समाप्तं हरे कृष्ण